ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री वेदपुरुषाय नमः। अथ खड्गन्यासः। ॐ मनोज्योतिर्जुषतामाज्यस्य बृहस्पतिर्यज्ञमिमन्तनोत्वरिष्टं यज्ञगोसमिमं दधातु विश्वे देवास इह मादयन्तामों प्रतिष्ठा। ॐ हृदयाय नमः। अबोध्यग्निः समिधा जनानां प्रतिधेनुमिवायति मुखासम्मा यह्वा इव प्रवयामुज्जिहानाः प्रभानवः सस्रतेनाकमच्छा। ॐ शिरसे स्वाहा। मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमृत आजातमग्निम्मा कविग्गो सम्राजमतिथिं जनानामासन्ना पात्रं जनयन्त देवाः। ॐ शिखाय वखट। ॐ मर्माणि ते बर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम्मा पुरोर्परीयो वरुणस्ते गृणोतु जयन्तन्त्वानुदेवा मदन्तु। ॐ कवचाय हुम्। ॐ विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्पात सम्बाहुभ्यान्धमति सम्भतत्रेर्द्यावा भूमि जनयन् देव एकः। ॐ नेत्रत्रयाय वौखट। ॐ मानस्तोके तनये मान आयुधिमानो गोकुमानो अश्वे खुरीरिखः मानो वीरान्नुद्रभामिनो बधीरे हविक्मन्तः सदमित्वा हवामहे। ॐ अस्त्राय फट। ध्यानं ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृत्तिं वसानं विश्वाद्यं विश्वबीजं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। अथ प्रथमोऽध्यायः। ॐ हरिः ॐ मा गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्मा गायत्री त्रिष्टुप् जगत्यनुष्टुप् पङ्क्त्या सह बृहत्युष्णिहा ककुप्सूचिभिः शम्यन्त्वा द्विपदाजाश्च दुपदा त्रिपदाजाश्च षट्पदाः विच्छन्दाजाश्च सछन्दाः सूचिभिः शम्यन्त्वा सा स्तोमाः सा छन्दस आवृतः सा प्रमाऋगयः सप्तदैव्याः पूर्वेगां बन्धामनुदृशधीरा अन्वालेभिरेरथ्यो नरश्मीन्ना यज्जाग्रतो दूरमुदैति दैवन्त तु सुप्तस तथैवैति दूरङ्गमं ज्योतिकां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। येन कर्माण्यपसो मनीषिणो यज्ञे गृह्णन्ति विदधे कुधीराः जतपूर्वं चक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्नरते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। येनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं माजेन यज्ञस्थायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् रचः सामजजो कुंखि यस्मिन् प्रतिष्ठिता रथना भाविवाराः यस्मिंश्चित्तज्ञो सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। सुखारथिरश्वानि वजन्मनुख्यान्ने नीयते भीषुभिर्वाजिन इवारित्प्रतिष्ठं जदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। ॐ मा सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात स भूमिज्ञो सर्पतस्पृत्वात्यतिष्ठत शाङ्गुलं मा पुरुष एवेदज्ञो सर्वं यद्भूतं यच्च भाव्यं मा उतामृतत्वस्येषानो जदन्येनातिरोहति। एतावानस्य महिमातोऽध्यायांश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वा उदयत्पुरुषः पादोऽस्येह भवत्पुनः ततोऽभिक्मं विक्रामत्साशनानशने अभि ततो विराट जायत विराजो अधिपुरुषः स जातो अत्यर्च्यत पश्चाद्भूमिमथो पुरः तस्मात् जिज्ञात् सर्पहुतः सम्भृतं मृगदाज्यं वा पशुंस्तांश्चक्रे वायव्यानारण्याग्राम्याश्चजे तस्मात् जिज्ञात् सर्पहुतर्चः सामानि जित्निरे छन्दागुंसि जित्निरे तस्माद्यजुस्तस्मादजायत तस्माद्श्वा अजायन्त जे केचो भयादतः गावो हजित्निरे तस्माज्जाता अजावयः तञ्जज्ञं बर्हिः प्रोक्षन् पुरुषं जातं क्रतः तेन देवा अयजन्त साध्यारिकयश्च जे यत्पुरुषं व्यदधोः कतिधाप्यकल्पयन्ना मुखं किमस्यासीत् किं बाहु किमूरोपादा उच्येते। ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरो तस्य च द्वैष्यः पद्भ्याग्शूद्रो अजायत
चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षज्ञो शीर्ष्णोद्योः समवर्ततापद्भ्यां वो मृद्दिशः श्रोत्रा तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वतः वसन्तोऽस्यासीदाजङ्ग्रेक्मध्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा जित्यज्ञन्तन्वाना अबध्नन् पुरुखं पशुम् यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न तेह नागं महिमानः सजन्त चित्रपूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसा च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टाभिदधद्रूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते अनाय प्रजापतिश्चरति गर्भे अन्तरजायमानो बहुधाभिजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थुर्भुवनानि विश्वा यो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तद्ब्रुवन्नाजस्वैवं ब्राह्मणो विद्यात्यस्य देवा असन्वशे श्रेष्ठते लक्ष्मीश्च पत्न्यावहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनोऽभ्यात्तम् इघ्नन्निघाण मुम्म इघाण सर्वलोकम् इघाण ॐ आशुः शिशानो भृगभो न भीमो घना घनः क्षोभणश्चर्खणीनाम् सङ्क्रन्दनो निमिष एकवीरः शतघूसेन अजयत्साकमिन्द्रः सङ्क्रन्दनेन निमिषेण जिष्णुना चित्कारेण तुष्यवनेन धृष्णुना तदिन्द्रेण जयत तत्सहध्वञ्जुधो नर इकुवस्तेन पृष्णा स इकुवस्तैः स निखङ्गिभिर्पशि सग्गुसृष्टा स युध इन्द्रो गणेन सग्गुसृष्टजित् सोमपाबाहुषर्जुक्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीया रथेन रक्षोः मित्राौ अपबाधमानः प्रभञ्जन्सेनाः प्रमृणो जुधाजयन्नस्माकमेध्यविता रथानाम् बलविज्ञायस्थविरः प्रवीरः सास्वान्वाजी सामान उग्रः अभिवीरो अभिसत्त्वा सहोजा जैत्रमिन्द्ररथमातिष्ठगोविता गोत्रभिदं गोविदं वज्रबाहुञ्जयन्तमज्मप्रमृणन्तमोजसा इमग्गुंसजाता अनुवीरयध्वमिन्द्रग्गुंसखायो अनुसग्गुरभध्वम् अभिगोत्राणि सागाहमानोदयो वीरः शतमन्युरिन्द्रः दुष्यवनः प्रेतनाखाडयुध्योऽस्माकग्गुंसेना अवतु प्रयुत्सो इन्द्रासान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्तुग्रह्म इन्द्रस्य पृष्णो वरुणस्य राज्ञ आदित्यानां मरुता कुशर्त उग्रह्म महामनसां भुवनच्यवानां घोघो देवानां जयतामुदस्थात उद्धरगयमघवन्नायुधान्युत्सत्वनां मामगानां मनाकुसे उद्वृत्रहन् बाजिनां बाजिनान्युत्रथानां जयतां जन्तुघोघाः अस्माकमिन्द्रः समृते खुध्वजे कुस्माकञ्जा इगवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्तु स्माउ उदेवा अवतावेको अमेघाञ्चित्तं प्रतिलोभयन्ति गृहाणाङ्गान्यप्वे परेहि अभिप्रेहि निर्धारतु शोकैरन्धेनामित्रास्तमसा सशन्ताम् अवसृष्टा परापत शरभ्ये ब्रह्मसघोषिते गच्छा मित्रान् प्रपद्यस्व मामीकां कञ्चनोच्छिकः प्रेता जयता नर इन्द्रो वः शर्म चक्षतो उग्रावः सन्तु बाहवो नाधिक्या यथा सथा असौजासेना मरुतः वरेखामभ्यैति न ओजसा स्पर्धमाना ताङ्गुहत तमसापप्रतेन जथामि अन्यो अन्यन्न जानन्न यत्र बाणाः सम्पतन्ति कुमाराभिषिका इव तन्न इन्द्रो बृहस्पतिरतिथिः शर्म यच्छतु विश्वाः शर्म यच्छतु मर्माणि दे बर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम् उरोद्भरीयो वरुणस्ते गृणोतु जयन्तन्त्वानुदेवा मदन्तु ॐ बिभ्राट् बृहद्विपतु सौम्यं मध्वायुर्दधत्यन्यपतावविरुतं भातजूतो जो अभिरक्षति त्मना प्रजाः पुपोख पुरुधाभिराजति उदित्यञ्जातवेदसं देवं वहन्ति केतवः दृशे विश्वाय सूर्यं जेनापावकचक्षसा भुरण्यन्तञ्जनाौ अनु त्वं वरुण पश्यसि दैव्यावध्वर्जु आगतगोरथेन सूर्यत्वचा मध्वाजज्ञगोसमञ्जाथे तं प्रत्नथायम्बेन चित्रं देवानां मातं प्रत्नथा पूर्वथा विश्वथेमथा ज्येष्ठता तिम्बरहि गतकुस्वर्विदं प्रतीचीनं व्रजनन्दोहसे धुनिमाशुञ्जयन्तमनुया सुप्रथसे अयम्बेनश्चोदयत् प्रश्निगर्भाज्योतिर्जरायुरजसोऽभिमाने इममपाग्मुसङ्गमे सूर्यस्य शिशुन्नपि प्रामतिभिरिहन्ति
चित्रञ्देवानामुदगादनीकं चक्षुरं मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगो सूर्य आत्मा जगतस्य सुखश्च आन इडाभिर्विदधे सुषस्तिविश्वानरः सविता देव एतु अभियथा जुवानो मत्सधानो विश्वं जगदभिवित्वे मनीखा यादत्यागच्च प्रत्रहन्नुदगा अभिसूर्जासृबन्तदिन्द्रते वशे तरणिर्विश्वदर्शतो ज्योतिकृतसि सूर्जा विश्वमाभासि रोचनम् तत्सूर्यस्य देवत्वं तन्महित्वं मध्याकृतोर्भिततग्गो सञ्जभार जते दयुक्तहरितः सधस्तादाद्रात्रि भासस्तनुते सिमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं गृणुते द्योरूपस्थे अनन्तमन्यदृषदस्य पाजः कृष्णमन्यद्धरितः सम्भरन्ति मण्महां असि सूर्यवडादित्यमहां असि मास्ते सतो महिमापनिष्यते धा देवमहां असि मट्सूर्यश्रवसा महां असि सत्रा देवमहां असि मह्ना देवानाम सूर्यः पुरोहितोऽभ्युज्योतिरदाभ्यम् श्रायन्त इव सूर्यं विश्वेदिन्द्रस्य भक्षदा वसूनि जाते जनमान ओजसा प्रतिभागन्नदीधिमा अद्या देवा उदिता सूर्यस्य निरग्मुहसः विवृता निरवद्याता तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उतद्यौः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यञ्च हिरण्ययेन सविता रथेन देवो जाति भुवनानि पश्यन् ॐ भू ॐ भ्वः ॐ स्वः ॐ मा नमस्ते रुद्रमन्यव उतोतैकवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा शन्तमया गिरिशन्तापि चाकशीः यामि कुङ्गिरिशन्तः हस्ते विवर्ग्यस्तवे शिवाङ्गिरित्रतां कुरुमाहिग्गोसीः पुरुखं जगता शिवेन पचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्पमिज्जगदेक्ष्मकुसुमना असता अध्यवोचदधिवक्ता प्रथमो देव्यो विकका अयोश्च सर्पाञ्चं भयन् सर्वाश जातु धान्यो धराचीः परासुवा असौजस्ताम्रो अरुण उत बुभ्रुः सुमङ्गलः जय चैनग्गो रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखाग्मुहेड ईमहे असौजो वसर्पतिनीलग्रीवो विलोहितः उदैनं गोपा अदृशरण्यदृशरण्युदहार्जः सदृष्टो मृडयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुके अथोजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तमुभयोराज्ञोर्जाम्बाजाश्चते हस्तैखवः पराता भगवो पप विजयन्धनुः कपर्दिनो विशल्यो बाणवां उत अनेशन्यस्य जा इकव आभुर्स्य निखङ्घधिः जाते हेतिर्मे धुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्तुमयक्ष्मया परिभुजा परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो ज इकुदिस्तवारे अस्मन्निधेहितम् अवतत्यधनुष्वग्गो सहस्राक्षशते कुदे निशीर्जशल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधायानातताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भगं मान उक्षन्तमुतमान उक्षितं मानो पदीः पितरं मोदमादरं मानः प्रिया सन्वो रुद्ररीरिकः मानस्तोकेतनये मान आयुगिमानो गोकुमानो अश्वे कुरीरिकः मानो वीरानुद्रभामिनो बधीरे हविकमन्ता सतमित्वा हवामहे नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः पिञ्जराय त्विकीमते पतीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बभ्लुषाय व्याधिनेन्नानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथायने क्षेत्राणां पतये नमो नमः सूताय हन्त्यै वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो भुवन्तये भारिवस्कृताय खदीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमः उच्चैर्घोखाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नाय तया धावते सत्त्वनां पतये नमो नमः सामानाय निव्याधिना व्याधिनीनां पतये नमो नमो निकङ्गिणे ककुभायस्तेनानां पतये नमो नमो निचैरवे परिचरायारण्यानां पतये नमो नमो पञ्चते परिपञ्चते स्थायूनां पतये नमो नमो निकङ्गिण इकुतिमते तस्कराणां पतये नमो नमः श्रृगायिभ्यो जिघाकुसद्भ्यो मृणतां पतये नमो नमो सिमद्भ्यो नक्तञ्चरद्भ्यो विकृन्तानां पतये नमः नम उष्णीखिणे गिरिचराय कुलुञ्चानां पतये नमो नम एकुमद्भ्यो धन्वायभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिददानेभ्यश्च वो नमो नम आयच्छद्भ्यो सद्भ्यश्च वो नमो नमोऽभ्यसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्यः आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो
नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो श्वेभ्यो शुभतिभ्यश्च वो नमो नमः आभ्याधिनेभ्यो विविध्यन्तिभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगुंहतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो भ्रातेभ्यो भ्रातपतिभ्यश्च वो नमो नमो ग्रत्सेभ्यो ग्रसपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो अरथेभ्यश्च वो नमो नमः क्षत्रिभ्यः संग्रहीतृभ्यश्च वो नमो नमो माद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निगातेभ्यः पुञ्जष्टेभ्यश्च वो नमो नमः स्वनिभ्यो मृगयुभ्यश्च वो नमो नमः शुभ्यः शुभतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः शर्भाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कवर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मेढुतमाय च गुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च परकीयसे च नमो वृद्धाय च सवृद्धे च नमोऽग्र्याय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्र्याय च शीभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च भगल्भाय च नमो जगन्याय च बुध्न्याय च नमः सोभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नमः उर्पर्जाय च खल्याय च नमो बन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुखेणाय च आशुरथाय च नमः शूराय च वभेदिने च नमो बिल्मिने च कवचिने च नमो बर्मिणे च बरोतिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो निगङ्गिणे च कुदिमते च नमस्तीक्ष्णे कवे च आयुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च भैषन्ताय च नमः कूप्याय च वट्याय च नमो वीध्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो बर्ह्याय च वर्घ्याय च नमो बात्याय च रेग्म्याय च नमो पास्तभ्याय च पास्तुभाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गवे च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो प्रक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः वार्जाय च वार्जाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च गोल्याय च नमः शुभ्याय च फेन्याय च नमः श्रीगत्याय च प्रवास्याय च नमः किग्घोशिलाय च क्षयणाय च नमः गवर्धिने च पुलस्तये च नमः हिरण्याय च प्रपथ्याय च नमो ब्रज्याय च गोष्ठ्याय च नमस्तल्प्या यजगेशाय च नमो रेदज्जाय च निवेक्ष्याय च नमः काट्याय च गवरेष्ठाय च नमः शुक्याय च हरित्याय च नमः पाग्मुसभ्याय च रजस्याय च नमो लोप्याय च लोप्या च नमः ऊर्भ्याय च सूर्भ्याय च नमः पर्णाय च पर्णशताय च नमः उद्गुरमाणाय च विघ्नते च नमः आगिदते च प्रगिदते च नमः इकुकृद्भ्यो धनुकृद्भ्यश्च वो नमो नमो वागिरिगेभ्यो देवानाग्मुहृदयेभ्यो नमो विचिन्वत्येभ्यो नमो विष्णुत्येभ्यो नमः आनिर्हतेभ्यः द्रापे अन्धसस्पते दरिद्रनीललोहित आसां प्रजानामेकां पशूनां माभेर्मारोङ्मोचनः किञ्चना ममता हिमा रुद्राय तवसे कवर्धिने क्षयद्वीराय प्रभरामहे मतिः जताशमसद्विपदे च दुपदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मा याते रुद्रशिवा तनुः शिवाभ्विश्वाहा भेखजी शिवा ऋतस्य भेखजी तया नो मृडजीवसे परिणो रुद्रस्य हेतिर्पृणक्तु परित्वेकस्य दुर्मतिरघायोः अवस्थिरा मघवद्भ्यस्तनुपमेढ्वस्तो गायतनयाय मृडा मेढुष्टम शिवतम शिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्तिं वसान आचर पिनाकं बिभ्रदागहि विकीर्द्रविलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगुहेतयोन्यमस्मन्निभवन्तु ताः सहस्राणि सहस्रशो बाहोस्तव हेतयः दासामीशानो भगवः पराचीनामुखाग्रधि असङ्ख्याता सहस्राणि च रुद्रा अधिभूम्यां मा तेखाकुसहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवेन्तरिक्षे भव अजितेखाकुसहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः शितिकण्ठादिवग्मुर्द्रा उपसृताः तेखाकुसहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः शितिकण्ठाः श्रुभा अजाक्षमाजराः तेखाकुसहस्रयोजने वधन्वानि तन्मसि जयवृक्षे कुशपिञ्जरा नीलग्रीवाभ्युलोहिताः तेखाकुसहस्रयोजने वधन्वानि तन्मसि जयभूतानामधिपतयोऽभिषिकासः गवर्धिनः तेखाकुसहस्रयोजने वधन्वानि तन्मसि जयपथाम्बतिरक्षय ऐलवृदा आयुर्जुधाः तेखाकुसहस्रयोजने वधन्वानि तन्मसि जयतीर्थानि प्रचरन्ति सृगाः तानि खङ्गिणः तेखाकुसहस्रयोजने वधन्वानि तन्मसि जैन्ये कुपि विद्यन्ति पात्रे कुपि पदो जनान्न तेखाकुसहस्रयोजने वधन्वानि तन्मसि च एतावन्तश्च भूयाकुसश्च दिशो रुद्रापि तस्थिरे तेखाकुसहस्रयोजने वधन्वानि तन्मसि नमोस्तु रुद्रेभ्यो जय दिवि जय गाम्बरगमिकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोधीचीर्दशोर्ध्वाः
तेभ्यो नमोऽस्तु ते नो वन्दु ते नो मृडयन्तु ते जन्तुघोषश्चनो द्वेष्टितमे काञ्जम्भे तद्मः नमोऽस्तु रुद्रेभ्यो जयन्तरिक्षे जय गाम्बात इकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वा तेभ्यो नमोऽस्तु ते नो वन्दु ते नो मृडयन्तु ते जन्तुघोषश्चनो द्वेष्टितमे काञ्जम्भे तद्मः नमोऽस्तु रुद्रेभ्यो जय पृथिव्यां जय कामन्नमिकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वा तेभ्यो नमोऽस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्तुघोषश्चनो द्वेष्टितमे काञ्जम्भे तद्मः ॐ भू ॐ भ्वा ॐ स्वा ॐ मा अभयग्नो सोमव्रते तव मनस्तनोखविव्रतः प्रजावन्तः सचेमहि एकते रुद्रभागः सहस्रस्राम्बिकया तञ्जुखस्वस्वाहैकते रुद्रभागः गुस्ते पशो अवरुद्रमजीमशवदेवं त्र्यम्बकं माजधानोपस्य संस्करत्यथानः श्रेयसंस्करत्यथानोऽप्यवसाययात वेगजमसि वेगजङ्गवेश्वाय पुरुषाय वेगजं मा सुगं मेघाय मेघ्यै त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमेव वन्दनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं मतिवेदनं मा उर्वारुकमेव वन्दनादितो मुक्षीयमामुतः एतत्ते रुद्रावसन्तेन परो मूजवतोतिः अवदधनन्वापि नागावसः कृत्तिवासा ऐग्मूसन्नः शिवोतिः त्र्यायुगञ्जमदग्नेः कश्यपस्य त्र्यायुगं मा जद्देवे कुत्र्यायुगं तन्नो अस्तु त्र्यायुगं मा शिवो नामासि स्वातिथिस्ते पिता नमस्ते अस्तु मामा ऐग्मूसिः निवर्तयाम्यायुगेन्नाद्याय प्रजननाय राय स्वोघाय सुप्रजास्वाय सुवीर्जाय ओं मा उग्रश्च भीमश्च ध्वान्तश्च धुनिश्चासा सभ्वांश्चाभियुग्वाच भिक्षिपः स्वाहा अग्निगोहृदयेन शनिगोहृदयाग्रेण पशुपतिं कृत्स्नहृदयेन भवञ्जग्नाशर्भं मत्स्नाभ्यामीशानं मन्युना महादेवमन्तः परशभ्येनोग्रं देवं वनुष्ठुनापसृटानुः सिंहीनिकोशाभ्यां उग्रं लोहितेन मित्रगोसौ प्रत्ययेन रुद्रं दौर्प्रत्ययनेन्द्रं प्रक्रीडेन मरुतो बलेन साध्यान् प्रमुदा भवस्य गण्ठ्यगोरुद्रस्यान्तः पार्श्व्यं महादेवस्य जागृच्छर्भस्य वनुष्ठोः पशुपतेः पुरी तथा लोमभ्या स्वाहा त्वचे स्वाहा लोहिताय स्वाहा मेदोभ्या स्वाहा मागुसेभ्या स्वाहा स्नाभ्या स्वाहा मज्जभ्या स्वाहा रेतसे स्वाहा पायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संजासाय स्वाहा अभ्यासाय स्वाहोद्यासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा घर्माय स्वाहा नकृत्यै स्वाहा प्रायश्चित्यै स्वाहा वेगजाय स्वाहा जमाय स्वाहान्तकाय स्वाहा मृत्यवे स्वाहा ब्रह्मणे स्वाहा ब्रह्मात्याय स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावा पृथिवीभ्यः स्वाहा ओं मा भाजशमे प्रसवशमे प्रयतिशमे प्रसिद्धिशमे धीतिशमे क्रतुशमे स्वरशमे श्लोकशमे श्रवशमे श्रुतिशमे ज्योतिषमे सुशमे जित्नेन कल्पन्तां मा प्राणशमे पानशमे व्यानशमे सुशमे चित्तञ्चम आदितञ्चमे भाक्षमे मनश्चमे चक्षुषमे श्रोत्रञ्चमे दक्षशमे बलञ्चमे जित्नेन कल्पन्तां मा ओजश्चमे साश्चम आत्मा च मे तनुश्चमे शर्म च मे भर्म च मे अङ्गानि च मे स्थीनि च मे परोगुंखि च मे शरीराणि च मे आयुष मे जरा च मे यत्नेन कल्पन्तां मा ज्येष्ठ्यं च मे आधिपत्यं च मे मन्युष मे भामश्च मे मश्च मे भश्च मे जयमा च मे महिमा च मे भरिमा च मे प्रतिमा च मे भरहिमा च मे द्राघिमा च मे वृद्धं च मे वृद्धिश मे यत्नेन कल्पन्तां मा सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे महाश मे क्रीडा च मे मोदश मे जातं च मे जनिक्यमाणं च मे सूक्तं च मे सुकृतं च मे जित्नेन कल्पन्तां मा ऋतं च मे मृतं च मे यक्ष्मं च मे नामयच्च मे जीवादुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सुखाश्च मे सुदिनं च मे जित्नेन कल्पन्तां मा जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे माश्च मे संविच्च मे न्यात्रं च मे सूश्च मे प्रसूश्च मे सीरं च मे लयश्च मे जित्नेन कल्पन्तां मा शञ्च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रविणं च मे भद्रं च मे श्रेयश्च मे पसीयश्च मे चषुश्च मे जित्नेन कल्पन्तां मा ऊर्च मे सून्द्रता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे शक्तिश्च मे सभीतिश्च मे गृहिश्च मे वृष्टिश्च मे जैत्रं च मे औद्वितीयं च मे जित्नेन कल्पन्तां मा रायश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभुच मे प्रभुच मे पूर्णं च मे पूर्णतरं च मे गुयवं च मे क्षितं च मे नं च मे क्षुच मे जित्नेन कल्पन्तां मा वित्तं च मे भेद्यं च मे भूतं च मे भविक्यं च मे सुगं च मे सुपथ्यं च मरिद्धं च मरिद्धिश्च मे क्लिप्तं च मे क्लिप्तिश्च मे मतिश्च मे सुमतिश्च मे जित्नेन कल्पन्तां मा ब्रीहश्च मे जवाश्च मे माकाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे
गोधूमा च मे मसूरा च मे यज्ञेन कल्पन्ताम् अश्मा च मे मृत्तिका च मे गिरय च मे पर्वता च मे सिकता च मे वनस्पतय च मे हिरण्यं च मे यश मे श्यामं च मे लोहं च मे सीसं च मे त्रभु च मे यज्ञेन कल्पन्ताम् अग्निशम आपश्च मे भीरुदश्च मे ओखदयश्च मे कृष्णपच्याश्च मे ग्राम्याश्च मे पशवारण्याश्च मे वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे यज्ञेन कल्पन्ताम् वसु च मे वसतिश्च मे कर्म च मे श्रुतिश्च मे रथश्च मे हेमश्च मे इत्याश्च मे गतिश्च मे यज्ञेन कल्पन्ताम् अग्निशम इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविता च मे इन्द्रश्च मे सरस्वती च मे इन्द्रश्च मे भूखा च मे इन्द्रश्च मे बृहस्पतिश्च मे इन्द्रश्च मे यज्ञेन कल्पन्ताम् मित्रश्च मे इन्द्रश्च मे वरुणश्च मे इन्द्रश्च मे धाता च मे इन्द्रश्च मे त्वष्टा च मे इन्द्रश्च मे मरुतश्च मे इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे यज्ञेन कल्पन्ताम् पृथिवी च मे इन्द्रश्च मे अन्तरिक्षं च मे इन्द्रश्च मे द्यौश्च मे इन्द्रश्च मे समाश्च मे इन्द्रश्च मे नक्षत्राणि च मे इन्द्रश्च मे दिशश्च मे इन्द्रश्च मे यज्ञेन कल्पन्ताम् अग्गोश्च मे रश्मिश्च मे दाभ्यश्च मे अधिपतिश्च मे उपागोश्च मे अन्तर्जामश्च मे ऐन्द्रवायवश्च मे मैत्रा वरुणश्च मे आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्ती च मे यज्ञेन कल्पन्ताम् आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुत्वतीयाश्च मे निक्यैवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पात्नीवतश्च मे आर्योजनश्च मे यज्ञेन कल्पन्ताम् सृजश्च मे जमसाश्च मे वायव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे दिगवणे च मे भूतभृश्च मे आदवनीयश्च मे भेदिश्च मे बर्हिश्च मे ववृतश्च मे स्वगाकारश्च मे यज्ञेन कल्पन्ताम् अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मे कुलयः शुक्वरयो दिशश्च मे यज्ञेन कल्पन्ताम् व्रतं च मर्यतपश्च मे तपश्च मे संवत्सरश्च मे होरात्रे ऊर्वष्ठीवे बृहद्रतन्तरे च मे यज्ञेन कल्पन्ताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पंचदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे त्रयोविंशतिश्च मे पंचविंशतिश्च मे सप्तविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे षच्च मे त्रयस्त्रिंशच्च मे यज्ञेन कल्पन्ताम् चतुस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे कर्त्रिंशच्च मे षच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे मे अष्टाचत्वारिंशच्च मे यज्ञेन कल्पन्ताम् त्रविश्च मे द्वितीयवाच्च मे द्वितीयौहि च मे पञ्चाविश्च मे च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्जवाच्च मे तुर्जौहि च मे यज्ञेन कल्पन्ताम् पष्ठवाच्च मे पष्ठौहि च मे उक्षा च मे वशा च मे रेखवश्च मे बेहच्च मे नड्मांश्च मे धेनुश्च मे यज्ञेन कल्पन्ताम् बाजाय स्वाहा प्रसवाय स्वाहा बीजाय स्वाहा क्रतवे स्वाहा बसवे स्वाहा अर्पतये स्वाहा अन्ने मुग्धाय स्वाहा मुग्धाय वैनग्गोषिनाय स्वाहा भिनग्गो शिनान्त्यायनाय स्वाहा अन्त्याय भौवनाय स्वाहा भुवनस्य पतये स्वाहा अधिपतये स्वाहा प्रजापतये स्वाहा यन्तेराण्मित्राय जन्तासि जमन ऊर्जे त्वा वृष्ट्यै त्वा प्रजानां त्वाधिपत्याय आयुर्जज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां चक्षुर्जज्ञेन कल्पतां श्रोत्रं यज्ञेन कल्पतां भाग्यज्ञेन कल्पतां मनो यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां ब्रह्मा यज्ञेन कल्पतां ज्योतिर्यज्ञेन कल्पतां स्वर्यज्ञेन कल्पतां पृष्ठं यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पतां स्तोमश्च जाजुश्च ऋक्षसाम च बृहच्च रथन्तरं च स्वर्देवा अगन्मामृता अभूम प्रजापतेः प्रजा अभूम बेट् स्वाहा ओम ऋचं वाचं प्रपद्ये मनोजजुः प्रपद्ये साम प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये भागो जहासौजो मयि प्राणापानो जन्मे छिद्रं चक्षुको हृदयस्य मनसो वातिद्रण्डं बृहस्पतिर्मे तद्दधातु छन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वाहा कया नक्षत्रा भुवदूती सदा वृथः सखा कया शचिष्ठया व्रता कस्त्वा सत्यो मदानाम् अग्मोहिष्टो मत्सदन्धसः दृढाचिदारुजे बसो अभिगुणः सखीनामविता चरित्रेणाम् शतं भवास्योधिभिः कया त्वन्न ऊत्यापि प्रमन्दसे प्रखण्डा कया स्तोत्रिभ्यः आभर इन्द्रो विश्वस्य राजति शन्नो अस्तुतिपदे शञ्चतुपदे शन्नो मित्रः शम्वरुणः शन्नो भवद्वर्जमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः शन्नो पातः भवदाकुशन्नस्तपतु सूर्यः शन्नः कनिक्रतदेवः पर्जन्यो अभिवरेगतो आनिशं भवन्तु नः शग्गोरात्रिः प्रतिधीयताम्
शन्न इन्द्राग्नि भवतामवोभिः शन्न इन्द्रावरुणारातहव्या शन्न इन्द्राभूषणाभाजसातौषमिन्द्रा सोमा सुविताय शञ्जोः शन्नो देवीरभिष्टय आपो भवन्तु पीतये शञ्जोरभिस्रवन्तु नः स्योना पृथिविनो भवानृक्षरा निवेशने यच्छानः शर्म सप्रथाः आपोहिष्ठामयो भुवस्तान ऊर्जे दधातना महेरणाय चक्षसे यो वः शिवतमो रासस्तस्य भाजयते हनः उषतीरिव मातरः तस्मा अरङ्गमामवोजस्य क्षयाय जिन्वता आपो जनयता जनः द्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वज्ञो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते द्रग्गो हमा मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्तः मा मित्रस्याञ्चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे धृते द्रग्गो हमा ज्योक्ते सन्द्रशुजिभ्या संज्योक्ते सन्द्रशुजिभ्या सम्मा नमस्ते हरसे शोचिके नमस्ते अस्वर्जिके अन्याउस्ते अस्मत्तवन्तु हेतयः पावको अस्मभ्यग्गो शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनयित्नवे नमस्ते भगवन्नस्तु जतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रिया न आप ओखदयः सन्तु दुर्मित्रियास्तस्मै सन्तु जोऽस्मान् द्वेष्टिजञ्जभयं जुग्मः तच्चक्षुर्देवहितं पुरस्ताच्क्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतको शृणुयाम शरदः शतं प्रप्रभाम शरदः शतमदीनाः स्याम शरदः शतं भूयश्च शरदः शतात ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ पयः पृथिव्यां पय ओखधि कुपयो दिव्यन्तरिक्षे पयोधाः पयस्पतिः प्रदिशः सन्तु मस्यम्मा ॐ विष्णोरराडमसि विष्णोः अष्टप्त्रेस्थो विष्णोः स्योरसि विष्णोर्ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा ॐ अग्निर्देवता भातो देवता सूर्यो देवता चन्द्रमा देवता बसवो देवता रुद्रा देवता आदित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्य मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरस्वरभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो शिवो नाम स्वधितिस्ते पिता नमस्ते अस्तु मामायज्ञोऽसीः निवर्तयाम्यायुकेन्नाध्याय प्रजननाय राय स्पोघाय सुप्रजास्त्वाय सुवीर्जाय ॐ विश्वानि देव सवितर्दुरितानि परासु वा यद्भद्रन्तन्न आसु वा ॐ द्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि ॐ मा सर्वेकाम्भ एकभेदाना गूरासो यत्सा मा सर्वेकामेवैनामेतद्वेदाना गूरासेनाभिखिञ्चति ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु।